दृश्यते किल स्क्रीन्? आं महोदय, दृश्यते। अस्तु। अष्टाध्यायी प्रवेशः इति ग्रन्थस्य नाम। अत्र 12 पाठः विभक्त्यर्थाः इति। अत्र 6 वाक्यानि लिखितानि सन्ति, सामान्यानि वाक्यानि। किमर्थम् इत्युक्ते तत्र प्रथमे वाक्ये बालकः विद्यालयं गच्छति, तत्र द्वितीया विभक्तिः। कविः लेखन्या लिखति, तत्र तृतीया विभक्तिः। आपणिकः ग्राहकाय फलं ददाति, चतुर्थी विभक्तिः ग्राहकाय। वृक्षात् पर्णं पतति, पंचमी। दशरथस्य पुत्रः रामः, षष्ठी विभक्ति। समुद्रे नौकाः सन्ति, सप्तमी विभक्तिः। एवम् अत्र भिन्न भिन्न विभक्तयः प्रयुक्ताः। इदानीं प्रतिविभक्तिं कश्चन विशिष्टः अर्थः वर्तते। कस्मिन् अर्थे का विभक्तिः प्रयुक्ता इत्यस्मिन् विषये एव कारकम् इति पदस्य प्रयोगः क्रियते। तदर्थमेव अयं पाठः अस्ति। कारकम् इति पदस्य कः अर्थः इति वयम् आदौ जानीमः, तदनन्तरं विभक्तिः इति। कस्मिन् अर्थे का विभक्तिः प्रयोक्तव्या इति अवगमनात् प्राक् प्रथमं कारकस्य विषये अवगन्तव्यं भवति। अत्र वाक्यद्वयम् अस्ति। पुत्रः वनं गच्छति, दशरथस्य पुत्रः वनं गच्छति। अनयोः द्वयोः वाक्ययोः कः भेदः अस्ति? दशरथः भेदः अस्ति। प्रथमवाक्ये दशरथस्य इति अपरम् अधिकम् एकम् अधिकं पदम् अस्ति साधु। इदानीम् अहं प्रश्नं पृच्छामि, कः गच्छति? तस्य उत्तरं किं भवति? पुत्रः गच्छति। पुत्रः गच्छति। उभयत्रापि समानम् उत्तरम् आयाति, पुत्रः गच्छति। इदानीं किम् उद्दिश्य गच्छति? वनं गच्छति। वनम् उद्दिश्य गच्छति इति उभयत्रापि सह एव उत्तरं प्राप्यते। इदानीं कस्य गच्छति इति यदि वयं प्रश्नं कुर्मः, कस्य गच्छति, प्रायः प्रश्ने एव दोषः। कस्य गच्छति इत्यत्र कीदृशः पुत्रः इति, कस्य गच्छति इति असाधु प्रश्नः, तस्य उत्तरं किमपि न लभ्यते। किन्तु कस्य पुत्रः इति वयं पृच्छामः चेत् तस्य उत्तरं भवति। कस्य पुत्रः? दशरथस्य पुत्रः। इदानीं पुनरेकवारं शृण्वन्तु। मम प्रश्नद्वयम्, आदौ प्रश्नद्वयं कृतं। कः गच्छति, किम् उद्दिश्य गच्छति? अत्र प्रश्नद्वये अपि गच्छति इति पदमस्ति। तृतीये प्रश्ने कस्य पुत्रः इति मम प्रश्नः जातः। इत्युक्ते वनं पुनश्च पुत्रः, एतौ द्वौ शब्दौ गच्छति इति क्रियापदम्। एतौ द्वौ शब्दौ पुत्रः वनं च क्रियापदेन सम्बद्धौ, साक्षात् क्रियापदेन सम्बद्धौ। दशरथस्य इति पदं पुत्रेण सम्बद्धः अस्ति, न तु साक्षात् क्रियापदेन सह। अत्र प्रश्नः अस्ति वा? अयं विचारः अवगतः वा? एकवारं वदतु महोदय। पुनरेकवारं वदामि। वनम् इति पदं साक्षात् क्रियापदेन सह सम्बद्धः अस्ति। किम् उद्दिश्य गच्छति? वनमुद्दिश्य गच्छति। कः गच्छति? पुत्रः गच्छति। पुत्र इति पदमपि साक्षात् क्रियापदेन सह सम्बद्धः अस्ति। किन्तु दशरथस्य इति यत् पदमस्ति द्वितीये वाक्ये, तस्य पदस्य सम्बन्धः
पुत्रपदेन सह अस्ति साक्षात् सम्बन्धः दशरथस्य पुत्रः कस्य पुत्रः दशरथस्य गच्छति इति यदि वयं वाक्यं वदामः इदानीं वनं गच्छति अर्थः अस्ति पुत्रः गच्छति अर्थः अस्ति वा महोदय दशरथस्य गच्छति इति वयं वदामः चेत् तत्र अर्थः अस्ति वा नास्ति दशरथस्य पुत्रः गच्छति तर्हि अर्थः अस्ति केवलं दशरथस्य गच्छति इत्यत्र मीनिंग नास्ति अर्थः नास्ति अतः दशरथस्य इति पदं साक्षात् क्रियापदेन सह सम्बन्धः नास्ति यस् इदानीम् एतत् उदाहरणम् इदानीं सिद्धान्तः कः सिद्धान्तः इत्युक्ते अत्र पठामि एवं च प्रथमवाक्ये सर्वाणि पदानि गमनक्रियया गच्छति सम्बद्धानि वर्तन्ते पुत्रः गच्छति वनं गच्छति पुत्रः वनं गच्छति तदेव प्रथमं वाक्यं किन्तु द्वितीयवाक्ये दशरथपदं गमनक्रियया न सम्बद्धं साक्षात् तस्य सम्बन्धः नास्ति क्रियापदेन सह यत् पदं क्रियापदेन सह सम्बन्धः अस्ति यत् क्रियया अन्वेति अथवा यत् क्रियया सम्बन्धः सम्बद्धः अस्ति तत् कारकम् कारकम् इत्यस्य कः अर्थः इति यत् पदं क्रियापदेन सह सम्बद्धः अस्ति तत् कारकम् इति उच्यते इतोपि लघु डेफिनेशन नाम अत्र अस्ति क्रियान्वयी कारकम् क्रियान्वयी कारकम् कति कारकाणि सन्ति इत्युक्ते 6 कारकाणि सन्ति ततः पूर्वं प्रथमवाक्ये पुत्रपदं वनपदं च गमनक्रियया अन्वितं वर्तते अतः तयोः कारकसंज्ञा वर्तते किन्तु दशरथपदस्य कारकसंज्ञा नास्ति यतोहि तस्य गमनक्रियया अन्वयस्य अभावः अस्ति अभावात् एतावत् पर्यन्तम् अवगतं वा आं महोदय आं महोदय अस्तु इदानीं महोदय क्रियान्वयी कारकम् इति सूत्रं वा नैव नैव एतत्तु एकं वाक्यम् इति सूत्रम् इति न कारकं नाम किं यत् क्रियया अन्वेति तत् कारकं डेफिनिशन् मध्ये वा पारिभाषिकं पदम् अस्मिन् शास्त्रे कारकम् इत्यस्य अयमेव अर्थः महोदय यत् क्रियया अन्वेति अन्वेति अथवा सरलवाक्येन वक्तव्यं चेत् यत् क्रियापदम् अनुसरति यत् क्रियापदम् अनुकरोति तत् कारकम् क्रियापदेन सह सम्बन्धः अस्ति साक्षात् सम्बन्धः अस्ति चेत् तत् कारकम् इदानीम् अत्र एकम् अपरं वाक्यम् अस्ति पिता धनं हस्तेन पुत्राय पिता धनं हस्तेन पुत्राय कोशात् गृहे ददाति इदानीं कः ददाति पिता ददाति पिता ददाति किं ददाति धनं ददाति केन ददाति हस्तेन ददाति कस्मै ददाति पुत्राय ददाति कस्मात् ददाति कोशात् कुत्र ददाति गृहे तर्हि अस्मिन् वाक्ये प्रतिपदं पिता धनं हस्तेन पुत्राय कोशात् गृहे च प्रतिपदं क्रियापदेन सह सम्बद्धः अस्ति साक्षात् सम्बद्धः अस्ति पिता ददाति धनं ददाति हस्तेन ददाति पुत्राय ददाति कोशात् ददाति गृहे ददाति इति खण्डशः अपि
वाक्यानाम् अर्थः अस्ति। अतः अत्र यः ददाति सः कर्ता, यत् यः ददाति सः कर्ता, यत् ददाति तत् कर्म, कर्तृकारकं कर्मकारकं, यद्वारा ददाति तत् करणं, यस्मै ददाति तत् संप्रदानम्। अत्र संप्रदानम् इति संप्रदानसूचकं पदं किम् अस्ति? यस्मै ददाति पुत्राय ददाति। पुत्राय, तर्हि पुत्राय संप्रदानकारकम् इति उच्यते। पिता कर्तृकारकं, धनं कर्मकारकं, हस्तेन करणकारकम्। एवं यस्मात् ददाति तत् अपादानम्, अपादानकारकं। कोशात् इति पदम् अपादानकारकं। यत्र देशे ददाति तत् अधिकरणम्, गृहे इति अधिकरणकारकम्। एवं षट् कारकाणि सन्ति। कर्ता, कर्म, करणं, संप्रदानम्, अपादानम्, अधिकरणम् इति षट् कारकाणि सन्ति। तानि एव एतानि षट् कारकाणि: कर्तृकारकं, कर्मकारकं, करणकारकं, संप्रदानकारकं, अपादानकारकं, अधिकरणकारकम्। अष्टाध्याय्यां तद्वाक्यं दृश्यते। इदं वाक्ये पिता धनं हस्तेन पुत्राय कोशात् गृहे ददाति। यद्वयं पिता रामस्य धनं हस्तेन पुत्राय कोशात् गृहे ददाति, रामस्य धनम् इति उपयुज्यते, किं भवति? रामस्य धनम्। इदानीं रामस्य ददाति, रामस्य ददाति इति वाक्यांशम्, अंशमेव वदामि। रामस्य ददाति, कस्य ददाति, कस्य ददाति इति प्रश्नस्य किम् उत्तरम्? तस्य उत्तरं वदामः चेदपि रामस्य ददाति, किं तत्र सम्पूर्णतया अर्थस्य अवगमनं भवति वा? इतोपि एकं पदं योजनीयं भवति, रामस्य धनं ददाति इति। तर्हि धनम् एव साक्षात् क्रियापदेन सम्बद्धः अस्ति, रामस्य इति धनपदेन सह सम्बद्धः। अतः षडेव कारकाणि, सप्तमं कारकं नास्ति, षट् एव कारकाणि। इदानीं प्रश्नः भवति। महोदय, भवान् उक्तवान् खलु महोदय, सर्वं क्रियापदस्य सम्बन्धम् अस्ति, तदेकवारं वदतु महोदय। इदानीं लघु लघु प्रश्नं करोमि। एतद् वाक्यं पिता धनं तद् न महोदय, तद् न। सर्वाणि पदानि वा, सर्वपदानि क्रियापदस्य सम्बन्धम् अस्ति। यत् पदं क्रियापदेन सम्बद्धम् अस्ति तत् कारकम्। अस्तु महोदय। यदि इदानीं मारुति महोदयः अत्र रामस्य इति पदं योजयामः इति उक्तवान्, अस्तु योजयामः। रामस्य इति पदं योजयामः चेदपि रामस्य इति पदं साक्षात् ददाति इति क्रियापदेन सह सम्बद्धः न। तद् निरूपयितुम् अहं प्रश्नं करोमि, कस्य ददाति? तस्य किम् उत्तरम् अस्य प्रश्नस्य, कस्य ददाति इत्यस्य? अस्तु, रामस्य ददाति इति वदामः उत्तरं, तेन किम् अवगमनं भवति? रामस्य ददाति, रामस्य किं ददाति? रामस्य धनं ददाति। यावत् वयं धनम् इति पदं न वदामः तावत् अस्माकं तस्य वाक्यस्य सम्पूर्णम् अवगमनं न भवति। अतः धनं ददाति साक्षात् क्रियापदेन सह सम्बन्धः अस्ति।
तत्पदं सम्बद्धम्। रामस्य इति पदं धनपदेन सह सम्बद्धम् अस्ति। तस्य धनं रामस्य धनं। किं ददाति? धनं ददाति। अतः षट् कारकाणि। अत्र एतानि षट् कारकाणि अवगतानि वा? कर्ता, कर्म, करणं, संप्रदानम्, अपादानम्, अधिकरणम्। व्याकरण अष्टाध्यायी व्याकरणे कश्चन क्रमः अस्ति। आदौ कारकस्य कथनं, तदनन्तरं कस्य कारकस्य कृते का विभक्तिः इति तदर्थं सूत्राणि सन्ति। वयं दृष्टवन्तः कर्तृकर्मणो किं कर्तृकरणयोः तृतीया इति एकं सूत्रं भवन्तः स्मरन्ति वा? यद् भगिनी अस्मान् बोधितवती। तद् ग्रीन् कलर् पुस्तके पुस्तकम् अस्ति वा? अस्ति महोदय। तत्र पेज् नम्बर् 4 तृतीया अस्ति अस्ति। पेज् नम्बर् 4 मध्ये लास्ट् सूत्रम् अस्ति कर्मणि द्वितीया इति। यदा कर्मकारकम् अस्ति तदा द्वितीया विभक्तिः प्रयोक्तव्या। किन्तु कर्मकारकं नाम किं? तत् पूर्वस्मिन् पेज् 3rd पेज् मध्ये अस्ति कर्तुरीप्सितमं कर्म इति। सो फस्ट् कारकम् इति किं? कति विधानि कारकाणि, तदनन्तरं प्रतिकारकं का विभक्तिः उपयोक्तव्या इति क्रमः अस्माकम् अष्टाध्याय्याम्। आदौ कारकं तदनन्तरं किम्? आदौ कारकं तदनन्तरं का विभक्तिः इति। अतः षड् कारकाणि अस्माभिः अवगन्तव्यानि। कर्तृकारकं नाम किं? कर्मकारकं नाम किं? करणकारकं नाम किं? संप्रदानकारकम्, अपादानकारकम्, अधिकरणकारकम्। अस्तु, इदानीं किञ्चित् अग्रे गच्छामः। तत्पूर्वम् इदानीं किं किम् एतानि कारकाणि इति ज्ञातुम् इतोपि एकः अंशः अस्ति। महान् अंशः, किन्तु अत्र संक्षेपेण उक्तं। धात्वर्थः। धातुपदस्य प्रतिधातोः अर्थद्वयं भवति। इत्युक्ते न तु भिन्न भिन्नः अर्थाः इति, अर्थस्यैव भागद्वयं। फलं व्यापारः इति। इदानीम् अत्र यदस्ति अनन्तरं पठामि, एकवारं शृण्वन्तु। गच्छामि। गच्छामि इत्यत्र कः व्यापारः इत्युक्ते पादयोः अग्रे स्थापनम्। आदौ वामपादस्य स्थापनम्, अनन्तरं दक्षिणपादस्य स्थापनम्। वामपादस्य स्थापनं, दक्षिणपादस्य स्थापनम्। अयमेव व्यापारः। गच्छामि गम् धातुः इत्यत्र कः व्यापारः इत्युक्ते पादशः अग्रे स्थापनम्। फलं किं? गच्छामि इत्यत्र किं फलं? मम मनसि विद्यालयं गच्छामि इति अस्ति। तर्हि गच्छामि इत्यस्य फलमस्ति विद्यालयप्राप्तिः। विद्यालयं यावत् अहं विद्यालयं न प्राप्नोमि तावत् पर्यन्तं मम गमनक्रिया प्रचलति। पुनरेकवारं वदामि, यावत् अहं विद्यालयं न प्राप्नोमि तावत् पर्यन्तं मम गमनक्रिया प्रचलति। सत्यं वा? आम् महोदय। इदानीम् इतोपि एकं क्रियापदमस्ति पठामि इति। अत्र कः व्यापारः इत्युक्ते तत्र पठनं नाम कश्चन ग्रन्थः अस्ति। ग्रन्थे अनेकानि पुटानि सन्ति। प्रतिपुटं वाक्यानि सन्ति। वाक्यानाम् अवलोकनं, पुनश्च वाक्यानां कथनम्, उच्चैः कथनं वा अथवा मनसि एव कथनं वा, अयमेव व्यापारः पठामि इत्यस्य। ग्रन्थः हस्ते स्वीकर्तव्यः, ग्रन्थः अवलोकनीयः, तत्र वाक्यानां कथनं कर्तव्यम्। अयमेव व्यापारः। फलं किम्?
पठनम् इत्यस्य फलं किं? यावत् कालम् अहं तस्मिन् ग्रन्थे वा तस्मिन् पुटे वा यानि वाक्यानि सन्ति तानि सर्वाणि वाक्यानि यावत् कालम् अहं न कथयामि तावत् कालं मया व्यापारः कर्तव्यः। तर्हि ग्रन्थस्य अवगमनं, ग्रन्थे विद्यमानानि वाक्यानि एव पठनस्य फलम्। स्पष्टता अस्ति वा? आम्। फलं किं, व्यापारः किम् इति। व्यापारं कः करोति? इदानीं गच्छामि, तत्र व्यापारः उक्तः, पादशः वामपादं दक्षिणपादं। व्यापारं कः करोति? अहमेव करोमि। कर्ता करोति व्यापारम्। अतः व्याकरणशास्त्रे व्यापारस्य आश्रयः कः इत्युक्ते कर्ता। कर्ता एव व्यापारस्य आश्रयः। फलस्य आश्रयः कः? अहं विद्यालयं गच्छामि। फलस्य आश्रयः कर्मपदमस्ति। चिन्तयन्तु, अहं विद्यालयं गच्छामि, व्यापारं कर्ता करोति। धातोः यत् फलम्, उद्दिष्टं फलमस्ति तत् कर्मपदं सूचयति। विद्यालयगमनपर्यन्तं गमनक्रिया कर्तव्या। अहं ग्रन्थं पठामि, व्यापाराश्रयः कर्ता अहम्। तत्र अहमेव ग्रन्थं हस्ते स्वीकरोमि, पुटानां परिवर्तनं करोमि, उपरितः अधस्तात् सर्वाणि वाक्यानि पश्यामि, वाचयामि। पठनक्रिया व्यापाराश्रयः कर्ता अहम्। तत्र फलं किं? ग्रन्थः। यदा ग्रन्थः समाप्यते तदा पठनक्रिया अपि समाप्यते। प्रश्नस्य अवकाशः। फलं किं, व्यापारः कः इति अस्माकं मनसि तत् स्पष्टता भवतु। ಫಲ ಅಂದ್ರೆ ಏನೋ ಒಂದು ಮಾಡಿದಾಗ ಸಿಗುವಂತದ್ದು ಅಂತ ಅಲ್ವಾ? फल ಅಂದ್ರೆ इदानीम् एकं कार्यं करोमि इत्युक्ते क्रिया। धातु किं बोधयति? क्रियामेव बोधयति। किम् उद्दिश्य तां क्रियां करोति तदेव फलं। किम् उद्दिश्य गमनक्रिया क्रियते? विद्यालयं प्राप्तुं, विद्यालयं गन्तुं। तो विद्यालयम् एव गमनक्रियायाः फलम्। ಅದನ್ನ ಫಲದಾಯಕ ಅನ್ಬೋದಾ? ಅದನ್ನ ಫಲದಾಯಕಂ ಅನ್ಬೋದಾ? ಫಲಂ ಅನ್ನೋದಕ್ಕಿಂತ ಫಲದಾಯಕಂ ಅನ್ಬೋದಾ? अत्र एतत्तु पारिभाषिकं पदम् इत्युक्ते अस्मिन् शास्त्रे फलम् इति उक्तं। फलम् इति तस्य नाम दत्तम्। इदानीम् अहं तण्डुलानां पाककार्यं करोमि, रैस् ग्रेन्स्। तत्र फलं किं? पाककार्यं। फलं भवति अन्नम्। महोदय, तद् अहं तण्डुलान् पात्रे स्थापयित्वा चुल्याः उपरि स्थापयित्वा अग्निप्रज्वलनं कृत्वा किञ्चित् कालम् अहं प्रतीक्षां करोमि। अस्तु, 1 घण्टा यावत्। तदनन्तरं यदा अहं पात्रे पश्यामि तदा अन्नं पक्वं भवति। तर्हि तत्र फलं किं? तण्डुलस्य मृदुत्वं। अन्नं सिद्धं भवति। तदेव अत्र इदानीं पठामः। तिङ् प्रत्ययाः कृत् प्रत्ययाश्च धातोः भवन्ति इति ज्ञातवन्तः। तिङ् प्रत्ययः पुनश्च कृत् प्रत्ययः धातुभ्यः विधीयन्ते। धातुः प्लस् तिङ् प्रत्ययः, धातुः प्लस् कृत् प्रत्ययः, अयमेव क्रमः अस्ति। तत्र धातोः अर्थद्वयं। पचति इत्यत्र पच् धातोः फलं किम् इत्युक्ते विक्लित्तिः। विक्लित्तिः नाम मृदुत्वादि परिणामः।
पूर्वं मृदुत्वं नासीत् राइस ग्रेन्स पाककार्यात् परं मृदुत्वं साधितं भवति सॉफ्ट भवति व्यापारः कः विक्लित्यनुकूला क्रिया इदानीं मृदुत्वं साधयितुं यद्यत् क्रियते तत् सर्वं व्यापारः पात्रस्थापनं वह्निज्वालनम् इत्यादि पात्रस्थापनं वह्निज्वालनम् इत्यादि क्रियया विक्लित्तिः भवति मृदुत्वं साधितं भवति अतः पच् धातोः फलम् अस्ति विक्लित्तिः व्यापारः अस्ति विक्लित्यनुकूला क्रिया एवं गच्छति इत्यस्य धातोः फलमस्ति मध्ये भवन्ति चेत् अधिकः शब्दः न भवति प्रभाकर महोदय म्यूट् मध्ये यदा अवकाशः अस्ति तदा अन्म्यूट् कृत्वा प्रश्नं पृच्छन्तु एवमेव गच्छति इत्यत्र गम् धातोः फलमस्ति अग्रिमदेशसंयोगः इदानीम् एकत्र अस्मि अग्रिमदेशसंयोगः अत्र अग्रिमदेशसंयोगः नाम प्रायः विद्यालयसंयोगः आपणसंयोगः अथवा अहं देशान्तरं गच्छामि चेत् मैसूरुनगरसंयोगः तदेव फलम् तेन देशेन सह अग्रिमदेशेन सह तद् अग्रिमदेशः 1 मीटर् भवतु 1 फीट् भवतु 1 किलोमीटर् भवतु 10 किलोमीटर्स् वा भवतु अग्रिमदेशसंयोगः व्यापारः कः तदनुकूला क्रिया पादस्य उन्नयनादिः एकं पादम् उन्नीय अग्रे स्थापनम् अपरं पादम् उन्नीय अग्रे स्थापनम् अथवा वाहने उपविश्य दूरगमनं तत्सर्वं गमनक्रियायाः अन्तर्भूताः व्यापाराः अहं किं वदामि मित्रं दूरवाणीं कृत्वा अहं वदामि अहम् आगच्छामि तेन सह अवगच्छति अस्तु सः अधुना उपविष्ट अहं नेवं विस्तरेण न वदामि अहम् अधुना आसने उपविष्टः अस्मि आदौ उत्तिष्ठामि तदनन्तरं द्वारं प्रति गच्छामि तदनन्तरं द्वारस्य उद्घाटनं करोमि गृहस्य बहिः गच्छामि द्वारस्य पिधानं करोमि तालस्य कीलनं करोमि यदि सोपानानि सन्ति तर्हि अहम् अवतरामि मुख्यद्वारं भवति तदपि उद्घाटयामि तदा मित्रं वदति मास्तु भोः आगच्छामि इति वदतु पर्याप्तम् किन्तु आगच्छामि इत्यत्र अन्तर्भूताः बह्व्यः क्रियाः सन्ति ताः अन्तर्भूताः क्रियाः एव व्यापारः इति उच्यते यदा अहं मित्रस्य स्थानं प्राप्नोमि मित्रदेशेन सह मम संयोगः भवति यत्र मित्रम् अस्ति तत्र अहमपि प्राप्नोमि चेत् तदनन्तरम् अहं पुनः न गच्छामि इत्युक्ते गमनक्रियायाः फलं सिद्धम् इति अस्तु तदेव वर्धते इति अपरं क्रियापदम् अस्ति वृद्ध धातुः वृद्ध इति धातुः तस्य धातोः फलम् अस्ति वृद्धिः व्यापारः अस्ति तदनुकूला क्रिया भूम्याः जल आहरणादिः वयं किं वदामः वृक्षः वर्धते इदानीं वर्धनस्य फलं कुत्र लक्ष्यते वृक्षे एव वर्धनार्थं या अन्तर्भूताः क्रियाः कर्तव्याः जल आहरणं तापग्रहणं तत्सर्वं ताः क्रियाः केन क्रियन्ते वर्धनक्रिया केन क्रियन्ते ताः क्रियाः वृक्षेण एव क्रियन्ते तत्र उद्यानपालकः न करोति उद्यानपालकः जलस्य सेचनं करोति किन्तु जलस्य पानं वृक्षः स्वयं करोति तर्हि वृद्धिः यत् फलमस्ति वर्धनस्य पुनश्च ये व्यापाराः सन्ति तद् उभयमपि वृक्षः एव करोति फलस्य आश्रयः अपि वृक्षः
व्यापारस्य आश्रयः अपि वृक्षः। एतादृशः धातुः एव अकर्मकः धातुः इति उच्यते। किमर्थम् इत्युक्ते फलस्य आश्रयः व्यापारस्य आश्रयः इति उभयस्य आश्रयः, आश्रयः नाम कः करोति इति भवन्तः चिन्तयन्तु, अथवा केन अनुभूयते इति, तद् वृक्षे एव वर्तते। इदानीं वर्धते इति धातुम् उपयुज्य अपरमेकं वाक्यं वदामि। बालः वर्धते। वर्धनार्थम् अन्नभक्षणं, क्रीडनं, पुनश्च दिनचर्या इत्यादिकं सर्वं बालः एव करोति। पुनश्च बालः एव गच्छता कालेन उन्नतः भवति, औन्नत्यं प्राप्नोति, हाइट इंक्रीज। तर्हि फलं कुत्र लक्षितम् अस्माभिः? बाले एव। वर्धनार्थं ये व्यापाराः कर्तव्याः, अन्नभक्षणादिकं सर्वं केन क्रियते? बालेन एव क्रियते। अतः फलस्य आश्रयः बालः, व्यापारस्य आश्रयः बालः। अतः एतादृशाः धातवः अकर्मकधातवः इति उच्यन्ते। किञ्चित् अग्रे गच्छामः। कर्ता कः? इदानीं व्याकरणशास्त्ररीत्या कर्ता कः? यः व्यापारस्य आश्रयः अस्ति सः एव कर्ता। धातोः अर्थद्वयं फलं व्यापारः इति। तत्र व्यापारस्य यः आश्रयः सः कर्ता। व्यापारस्य आश्रयः सः कर्ता। इदानीम् एकं लघु उदाहरणं। पाचकेन पच्यते। अत्र कः कर्ता? पाचकः। पाचकः इत्यत्र पच् धातोः फलमस्ति विक्लित्तिः। विक्लित्तिः नाम मृदुत्वं, सॉफ्टनेस। व्यापारः अस्ति तद् मृदुत्वं प्राप्तुम् अनुकूलाः क्रियाः। विक्लित्यनुकूला क्रिया पात्रस्थापनादिः व्यापारः। पात्रस्थापनं, वह्निज्वालनम् इत्यादि क्रिया केन क्रियते? पाचकेन क्रियते। अतः पाचकः व्यापारस्य आश्रयः। तस्मात् तस्य कर्तृसंज्ञा। अकॉर्डिंग टू व्याकरणं कः कर्ता इत्युक्ते धातोः व्यापारस्य आश्रयः सः एव कर्ता। व्यापारस्य आश्रयः एव कर्ता। कर्तुः कर्तृकारकस्य का विभक्तिः नाम तृतीया विभक्तिः। अर्थे भवन्तः एकवारं पश्यन्तु। कर्तृकरणयोः तृतीया इति एकं सूत्रमस्ति पेज नंबर 5 मध्ये। कर्तृकरणयोः तृतीया। यदि कर्तृपदमस्ति तर्हि तस्य तृतीया विभक्तिः एव। अंगीकारः अस्ति वा? महोदय। प्रथमा विभक्तिः कर्तृपदं न बोधयति वा? बोधयति। अत्र तु केवलं तृतीया विभक्तिः इति उक्तम्। प्रातिपदिका लिंग परिणाम एतत् प्रथमा विभक्ति बोधयति। तत् इतोपि विस्तरेण पश्यामः। किन्तु व्याकरणशास्त्रानुसारं कर्तृपदस्य तृतीया विभक्तिः एव विधातव्या। तृतीया विभक्तिः एव प्रयोक्तव्या। कर्तृपदम् अस्ति चेत् तृतीया विभक्तिः एव। वृक्षेण वर्ध्यते। वृक्षेण वर्ध्यते। अत्रापि वृद्धिः फलं। तदनुकूला क्रिया भूमेः सकाशात् जल आहरणादिः तदपि वृक्षेण एव क्रियते। अतः वृक्षः वर्धन व्यापारस्य कर्ता। अतः वृक्षस्य तृतीया विभक्तिः। पुनश्च एतत् सूत्रं वर्तते स्वतन्त्रः
कर्ता इति। स्वतन्त्रः कुत्र तत् स्वातन्त्र्यं वर्तते? व्यापारस्य आचरणे स्वतन्त्रता। निर्बन्धः ब्लॉकेज कंडीशन्स किमपि न भवति। कर्ता यथेच्छं व्यवहर्तुं शक्नोति, सः स्वतन्त्रः। निर्बन्धः अस्ति चेत् इत्युक्ते डिपेंडेंस अस्ति चेत् कर्ता न, तत् अन्यत् कारकं भवति। स्वतन्त्रः अस्ति चेदेव कर्ता कर्तृकारकं सिद्ध्यति। एवं कर्मकारकम् इति किम्? फलाश्रयः कर्म। धात्वर्थस्य फलस्य आश्रयः कर्म इति उच्यते। पाचकः ओदनं पचति। अत्र पच् धातोः किं फलं? मृदुत्वं, विक्लित्तिः, मृदुत्वादि विक्लित्तिः। कुत्र भवतु इति पाचकः इच्छति, ओदने मृदुत्वं भवतु। अतः फलाश्रयत्वात् ओदनः कर्म। ओदनः ओदनं, तद् ओदनः इति पुल्लिङ्गं पदम्। अतः ओदनः कर्मकारकं स्वीकरोति। कर्मणः का कर्मकारकस्य का विभक्तिः? द्वितीया विभक्तिः। एवं बालकः ग्रामं गच्छति। अत्र अग्रिमदेशसंयोगः एव गमनक्रियायाः फलम्। बालकः स्वस्य संयोगः कुत्र भवतु इति इच्छति? ग्रामे भवतु इति इच्छति। अतः फलाश्रयत्वात्, गमनक्रियायाः फलाश्रयत्वात् ग्रामः एव कर्मसंज्ञां प्राप्नोति। कर्मपदमस्ति चेत् तत्र द्वितीया विभक्तिः। अतः अत्र ग्रामम् इति रूपं प्रयुक्तम्। वृक्षः वर्धते इत्यत्र वृद्धिः फलमस्ति। एतत् फलं कुत्र वर्तते? वृक्षे अस्ति। तद् अनुकूला क्रिया जल आहरणादिः अपि वृक्षे एव वर्तते। फलमपि वृक्षे वर्तते, तद् अनुकूला क्रिया अपि वृक्षे वर्तते। अतः अत्र व्यापाराश्रयः फलाश्रयः च वृक्षः एव। एवं च अत्र वृक्षस्य कर्तृसंज्ञा कर्मसंज्ञा उभयमपि वृक्षः एव। कर्तृसंज्ञा कर्मसंज्ञा, फलाश्रयत्वात् व्यापाराश्रयत्वात्, इदं द्वयमपि भवितुम् अर्हति। एतादृशस्थाने कर्तृसंज्ञा एव तिष्ठति। यस्य धातोः प्रयोगे फल व्यापारयोः उभयोः आश्रयः समानः भवति, सः धातुः अकर्मकः इति उच्यते। तद्यथा वृद्धिति धातुः, तस्य प्रयोगे फलस्य व्यापारस्य च आश्रयः वृक्षधातुः। अतः वृद्धातुः अकर्मकः। यस्य धातोः प्रयोगे फलव्यापारयोः आश्रयः भिन्नः भवति, सः धातुः सकर्मकः। धावति, बालकः विद्यालयं धावति। अध्यापकः ग्रन्थं पाठयति। बालकः ग्रामं गच्छति। व्यापाराश्रयः एकत्र, फलाश्रयः अपरत्र। अतः तत्र कर्तृकारकं पदं भिन्नं, कर्मकारकं पदं भिन्नं। तादृशः धातुः उच्यते सकर्मकः धातुः इति। तावत् पर्यन्तं स्पष्टं वा? इतोपि एकवारं भिन्नरीत्या वक्तव्यं वा? टू मच ಆಯ್ತಾ? ಏನಿಲ್ಲ, ಕರೆಕ್ಟ್ ಆಗಿದೆ. ಬಿಕಾಸ್ ಇಲ್ಲಿವರೆಗೂ ನಮಗೆ ಯಾರ್ ಕಹ ಕರೋತಿ ಸಹ ಕರ್ತ, ಕಿಂ ಕರೋತಿ ತತ್ ಕರ್ಮ ಇತಿ ಸರಳ ಬೋಧನಂ. ತತ್ ಅಸ್ಮಾಕಂ ಶಿಕ್ಷಾ ಕೋವಿದ ಪ್ರವೇಶ ಪರಿಚಯಸ್ತರೆ. ಕಹ ಕರೋತಿ ಸಹ ಕರ್ತ, किं करोति तत्कर्म इति अस्माकं सरलबोधः। इदानीं किञ्चित् अस्माभिः अग्रे गन्तव्यं। तदर्थम् अस्माभिः किम् उक्तम्? अत्र धातुपदं स्वीकर्तव्यं।
एकनिमिषं वैट् बोर्ड् उद्घाटयामि। धातुपदं स्वीकर्तव्यं, तत्र अर्थद्वयं भवति। फलं द्वितीयः अर्थः कः? व्यापार व्यापारः, क्षम्यताम्, व्यापारः। यः व्यापारस्य आश्रयः अस्ति इत्युक्ते यः व्यापारं करोति तस्य किं संज्ञा भवति? कर्तृसंज्ञा। कर्तृसंज्ञा। किं फलस्य आश्रयः नाम किम् उद्दिश्य, किं मनसि उद्दिश्य सः व्यापारः करोति तद्भवति कर्मसंज्ञा, कर्मकारकम् अथवा कर्मसंज्ञा। एतदेव संक्षेपेण कथनम्। एतावत् पर्यन्तम् एतदेव अस्माभिः दृष्टं। फलम् इति एकः अर्थांशः, व्यापारः इति एकः अर्थांशः। अस्माकं सरलं भवतु इति गम् धातुः स्वीकृतः। अत्र पादविन्यासः इति व्यापारः, प्लेसिंग ऑफ द फीट। पद्भ्यामेव गच्छति इति अहं चिन्तयामि, न तु विमानेन अथवा रेल्यानेन। पद्भ्यामेव गमनक्रिया क्रियते। सो पादविन्यासः एव व्यापारः। व्यापारः नाम कः? अन्तर्भूतक्रिया इति सरलतया। अन्तर्भूतक्रिया, अन्तर्भूतक्रिया इत्येव व्यापारः। पुनश्च अत्र फलं भवति किमपि स्थानं, तदेव ग्रन्थे उक्तम् अग्रिमदेशसंयोगः इति। सरि, पदविन्यासः कः करोति? यः पदविन्यासं करोति सः कर्ता, व्यापारस्य आश्रयः। पदविन्यासं किमर्थं करोति? किमपि स्थानं प्राप्तुं, तदेव गमनक्रियायाः फलं, तदर्थमेव अत्र कर्म। इदानीं मारयति इति पदं, धातुपदं स्वीकरोमि। मारयति, अत्रापि फलं पुनश्च व्यापारः। इदानीं मारणक्रियां कः करोति? यः मारणक्रियां करोति सः एव कर्ता। इत्युक्ते अत्र चिन्तयामः, किञ्चित् कल्पनां कुर्मः। खड्गं स्वीकृत्य खड्गेन प्रहारं करोति चेत् शत्रुः मरणं प्राप्नोति। तर्हि अयं व्यापारः, एतं व्यापारं कः करोति? सः एव कर्ता। इदानीम् अत्र किमपि लिखामि, रामः रावणम् इति। तर्हि अत्र कर्ता अस्ति रामः, यतोहि मारणव्यापारं तदेव तद् रामः एव करोति। अतः रामस्य पदस्य कृते कर्तृसंज्ञा, रामः कर्ता भवति। फलं किं? फलं कुत्र लक्षितव्यम्? अस्तु, अहं रावणं मारयामि, किन्तु यदि विभीषणः मरणं प्राप्नोति चेत् तर्हि व्यर्थं तत्। मरणफलं कुत्र प्राप्तव्यम् इत्युक्ते रावणे एव प्राप्तव्यं, रावणम् एव मृतं भवेत्। अतः फलम् अस्ति, मारणक्रियायाः फलम् अस्ति रावणम्। यदा रावणः मृतः भवति तदा रामः पुनः खड्गस्य प्रहारं न करोति, यतोहि इष्टं फलं साधितं। कर्ता व्यापाराश्रयः, कर्म फलाश्रयः। सरलबोधनार्थं वयं किं वदामः? कः करोति इत्यस्य उत्तरं कर्ता। कं करोति, कं करोति अथवा किं करोति इत्यस्य कर्म इति सरल अवगमनार्थं। किन्तु
शास्त्ररीत्या परामर्शः क्रियते चेत् the source for that identification of who is karta and which is karma tatra व्यापाराश्रयः कर्ता फलाश्रयः कर्म इति अवगन्तव्यम्। पुनः अत्र गच्छामि। इदानीम् अपरः कश्चन अंशः भक्तः देवं भजति। अत्र भक्तः देवं भजति। भज धातोः फलं किम् अस्ति? तुष्टिः, सन्तोषः, सन्तृप्तिः। व्यापारः कः? तद् अनुकूला क्रिया। नमस्कारं करोति, पुष्पम् अर्पयति अथवा गानं कीर्तयति। तत् तुष्टिं साधयितुं ताः क्रियाः क्रियन्ते, ताः सर्वाः व्यापारः इति उच्यते। व्यापारः केन क्रियते? व्यापारः कुत्र वर्तते? भक्ते वर्तते। भक्तः एव व्यापारं करोति, अतः भक्तः कर्ता। भक्तः तुष्टिः कुत्र भवतु इति इच्छति? देवे। देवः तुष्टः भवतु इत्येव भक्तस्य मनसि इच्छा वर्तते। तर्हि तुष्टि इति भावस्य आश्रयः देवः। तुष्टि भावस्य आश्रयत्वात् देवः कर्म। कर्तुः ईप्सितम्। ईप्सितं नाम इच्छाकृता इति। यत् कर्त्रा, यत् कर्त्रा तृतीया विभक्तिः, यत् कर्त्रा इष्टम् ईप्सितं तदेव कर्मपदम्, तदेव कर्मकारकम् इति कारकस्य डेफिनिशन्, कर्मकारकस्य डेफिनिशन्। ईप्सितं किं? फलमेव तत्र ईप्सितम् अस्ति। तुष्टिः, सा च तुष्टिः कुत्र भवतु? देवे भवतु। अतः देव कर्मपदं कर्मसंज्ञां प्राप्नोति। यदि कर्मसंज्ञां प्राप्नोति तर्हि अपरं सूत्रम् अस्ति द्वितीया इति। द्वितीया इति अपरं सूत्रम् अस्ति। आदौ फर्स्ट we have to associate karakam, then based on the karakam we have to associate vibhakti. Two-step process. Step 1, identify the karakam. To identify main karakams, we should know the dhatus phalashrayah and vyaparashrayah. If it is phalashrayah, we give it the name karma. If it is vyaparashrayah, we give it the name karta. Once it is karta, we know we have to give tritiya vibhakti. Once it is karma, we know we have to give prathama vibhakti. This is the sequence. Dhatuhu, dhatoho arthadvayam, phalashrayah kaha, कर्मसंज्ञा। व्यापाराश्रयः कः? कर्तृसंज्ञा। कर्मणः कृते द्वितीया विभक्तिः, कर्तुः कृते तृतीया विभक्तिः इति क्रमः। This is the logical sequence established by Panini in Ashtadhyayam. Okay, then one small concept I'll tell and then we will stop. For that I will use very small. Now pathati, we will just take one kriya padam, pathati. Can you tell all the details that this kriya padam is revealing? Kim etat kriya padam prakashayati? Kim jnanamsham etat kriya padam prakashayati? पठति। कः पठति? कः पठति इति वदति वा? न, किमपि न वदति, पठति एव। किं पठति? किं पठति? किं पठति? कुत्र पठति? लिखितम्। इदानीं कः पठति इति वदति। कथं वदति इति अहं वदामि। साधु उत्तरमेव अस्ति। कः पठति इति अवश्यं वदति। रामः पठति। अत्र अहं पदत्रयं लिखामि।
पठति इति कथनेन वयम् एतत्तु अवश्यं जानीमः यत् अहं न त्वं न कश्चन अन्यः इति। तद् ज्ञायते वा? आम्। आं महोदय। केन अंशेन एतद् ज्ञायते? अहं न पठामि, त्वं न पठसि, अन्यः कश्चन पठनक्रियां करोति इति। पुरुषः, प्रथमपुरुषः। पठति इत्यस्य प्रथमपुरुषः अस्ति। तेन अस्माकं ज्ञानं भवति यत् एतां क्रियाम् अहं न करोमि, त्वं न करोषि, अन्यः कश्चन करोति इति। तेन कः कर्ता इति किञ्चित् ज्ञानं प्राप्तम् अस्माभिः। अहं न त्वं न, अन्यः कश्चन इति। इतोपि एकम् अंशं वदति। कुत्र पठति शक्यते वा महोदय? कुत्र पठति इति पदं साक्षात् वदति वा? गृहे पठनक्रिया प्रचलति, मार्गे पठनक्रिया प्रचलति इति केवलं पठति इति शब्देन तद् ज्ञानम् अस्माकं न भवति। किं पठति? किं पठति? ग्रन्थं वा भवतु, वार्तापत्रिकां वा भवतु, न ज्ञायते किल। किमर्थं पठति? किमर्थमपि न ज्ञायते। परीक्षार्थं वा विनोदार्थं वा इति। कति जनाः पठनक्रियां कुर्वन्ति इति ज्ञायते वा? पठति इति धातुपदेन। आं महोदय, एकवचन। एकवचने अस्ति। तर्हि निश्चितं किल यत् एकः एव पठनक्रियां करोति इति। 10 जनाः कुर्वन्ति इति पठति इति पदं न बोधयति। एकः एव करोति इति। तदपि ज्ञानम् अस्मिन्नेव पदे तज्ज्ञानमपि अस्ति। कति जनाः एतां क्रियां कुर्वन्ति इति। इतोपि एकम् अंशम् एतत् पदम् अस्मान् बोधयति। कदा पठति वा? कदा पठति? वर्तमानकाले। न तु गतवर्षे, न तु आगामिनी वर्षे। अधुना एतां क्रियां कश्चन एकः जनः करोति। वर्तमानकाले कश्चन एकः जनः करोति वर्तमानकाले। तर्हि अंशत्रयम् अस्माकं बोधितम्। अंशत्रयम्। एतत् पुरुषः वदति। लकारः पुरुषः वचनं। पुनश्च अत्र पठनम् एव क्रिया इति अस्माभिः कथं ज्ञातं? पठनम् एव क्रिया, न तु चलनं, न तु भक्षणं, न तु मारणं। धातुः। अतः क्रियामपि वदति, क्रियामपि बोधयति। पठनम् इति। अत्र इदानीम् अंशद्वयम् अस्ति। पट् इति धातुः, तिप् इति प्रत्ययः। ती इत्यनेन एव एकः एव करोति, वर्तमानकाले एव करोति। सः अहं न, त्वं न, कश्चन अन्यः। पट् इति धातुः अस्माकं बोधयति पठनं करोति इति। अतः ती इति पदम् अस्माकं कृते कः कर्ता इति उपायं सूचयति। अहं न, त्वं न, कश्चन अन्यः इति। अतः पठति कर्तरिप्रयोगः इति उच्यते। किमर्थं कर्तरिप्रयोगः उच्यते? यतोहि कर्तुः विषये सः एकः एव कर्ता, सः अन्यः, सः वर्तमानकाले पठनक्रियां करोति। एतावत् ज्ञानं बोधयति। अतः कर्तरिप्रयोगः। पुनश्च एतदेव अभिहितम् इति उच्यते। उक्तम्, अभिहितम्। किम् अभिहितं? कः कर्ता, कति कर्तारः, कदा तत् कर्ता कार्यं करोति, किं कार्यं करोति। अभिहितं नाम उक्तम्। एतावत् पर्यन्तं स्मरन्तु। पुनश्च
बुधवासरे वा सोमवासरे वा अग्रे अनुवर्तयिष्यामि। अयम् अंशः स्मर्तव्यः। अभिहितत्वम्, अभिहितं नाम किम्? केवलं ति इति एकाक्षरं कियत् ज्ञानम् अस्मान् बोधयति इति भवन्तः पश्यन्तु। पठनं बोधयति। महोदय, अभिहितम् इत्युक्ते इन्क्लूडेड् इति वा? अभिहितं नाम उक्तम् इति सामान्यः अर्थः। अभिहितं नाम उक्तं, पर्यायपदमस्ति। किं किम् उक्तम् इत्युक्ते एते अंशाः उक्ताः। तदर्थम् अभिहितम् इति पदं किमर्थं प्रयुक्तवान् इत्युक्ते सूत्रेषु अभिहितम्, अनभिहिते इति सूत्रम् अस्ति। तदस्माकं पाठ्यक्रमे अपि अस्ति, अभिहितम् अनभिहितम् इति। अभिहितं नाम किम् इति आदौ यदि वयं जानीमः तदनन्तरं सुलभं भवति। तर्हि अस्मिन् पाठे अंशद्वयम्। एकं तु फलं व्यापारः। एकवारं भवन्तः मनसि चिन्तयन्तु, अहं पिबामि, कः व्यापारः किं फलम्? अहं लिखामि, कः व्यापारः किं फलम्? अहं पश्यामि, कः व्यापारः किं फलम्? इति प्राक्टिस् भवतु। एतावत्पर्यन्तं धातुपदं नाम एकः एव अर्थः मनसि आगच्छति। इदानीं तस्य अर्थस्य द्विधा अवगमनं साधयन्तु। फलार्थः व्यापारार्थः इति। अपरः अंशः अस्ति ति। इदानीम् एवमेव लिखन्ति इति एकं स्वीकुर्वन्तु अभ्यासार्थं। किं किं ज्ञायते? रूपा भगिनी म्यूट् करोतु, रूपा भगिनी। लिखन्ति इति एकं नूतनं पदं स्वीकुर्वन्तु। तत्र किं किं ज्ञायते? एवमेव लिखामः इति एकं नूतनं पदं स्वीकुर्वन्तु। के अंशाः ज्ञायन्ते? बहुत्वं, कति जनाः, कः, वयं, कालः, वर्तमानकालः, का क्रिया, लेखनक्रिया। एतत् सर्वम् एकस्मिन् धातुपदे अभिहितम्, उक्तं, प्रकाशितम्, अभिव्यक्तम्। अस्तु, अत्र स्थगयामि, क्षम्यताम्। स्क्रीन् शेर् आफ् करोमि। रेकार्डिंग अपि स्टॉप करोमि। कुत्र अस्ति?